संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने सर्वनाम शब्दों का प्रयोग करना सीख लिया। इस पाठ में विशेषण, विशेष्य भाव के बारे में जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतीनां हार्दं स्वागतम्। वयं पूर्वतन पाठे सर्वनाम्नां विभक्तीनां विषये अभ्यासं कृतवन्तः। सम्यक् अभ्यासमपि कृतवन्तः, वाक्यानि अपि उक्तवन्तः। इदानीं विशेषण विशेष्य भाव विषये सम्यक् अभ्यासं कुर्मः। इदानीं कानिचन वाक्यानि वदामि, सावधानतया शृण्वन्तु। तत्र किं लक्षितम् इत्यपि अनन्तरम् अहं पृच्छामि। का सम्यक् उत्तरं वदति इति पश्यामः। उत्तमः बालकः, स्वच्छः कटः, विशालं क्रीडाङ्गणं, श्वेतः चन्द्रः, उन्नतं भवनं, नूतनं वस्त्रम्। एवं कानिचन वाक्यानि अहम् उक्तवान्। अत्र कः विशेषः लक्षितः? का वदति? भवती जानाति वा? आम् महोदय, भवान् बहूनि वाक्यानि उक्तवान्। अत्र सर्वत्रापि शब्दद्वयमेव अस्ति। बहु समीचीनम्। उत्तमतया सर्वाः अपि लक्षितवत्यः इति अहं चिन्तयामि। शब्दद्वययुक्तं वाक्यमेव अहम् उक्तवान्। उत्तमः बालकः। एतयोः द्वयोः शब्दयोः मध्ये किञ्चन वैशिष्ट्यम् अस्ति। उदाहरणार्थम् उत्तमः बालकः। बालकः कथमस्ति? बालकः उत्तमः अस्ति। अत्र बालके विद्यमानं विशेषम् अंशम् उत्तमशब्दः बोधयति। बालके विद्यमानं विशेषगुणम् उत्तमशब्दः बोधयति। एवं उत्तमशब्दः विशेषणम्। विशेषणयुक्तं पदं विशेष्यम्। अतः अत्र बालकः विशेष्यम्, उत्तमः विशेषणम्। उत्तमः बालकः, उत्तमः इति पदं विशेषणं, बालकः इति पदं विशेष्यम्। एवमेव कानिचन अन्यानि उदाहरणानि अपि ददामि। श्वेतः चन्द्रः। चन्द्रः कथमस्ति? चन्द्रः श्वेतः अस्ति। एवं चन्द्रे विद्यमानं विशेषम् अंशं श्वेतः इति पदं वर्णयति। अतः श्वेतः इति पदं विशेषणं, चन्द्रः इति पदं विशेष्यम्। उन्नतं भवनं। भवनस्य विशेषम् अंशम् उन्नतमिति पदं बोधयति। अतः उन्नतमिति पदं विशेषणं, भवनमिति पदं विशेष्यम्। ज्ञातं वा? आम्, ज्ञातम्। विशेषं यत् पदं बोधयति तत् विशेषणं। विशेषणेन युक्तं पदं विशेष्यम्। वाक्यानि वदामि। विशेषणं किं, विशेष्यं किम् इति वदन्तु। सुन्दरः बालकः। विशेषणं किं, विशेष्यं किम्? सुन्दरः विशेषणं, बालकः विशेष्यम्। स्वच्छं वस्त्रं। स्वच्छं विशेषणं, वस्त्रं विशेष्यम्। उन्नतं भवनं। उन्नतं विशेषणं, भवनं विशेष्यम्। दीर्घा वेणी। दीर्घा विशेषणं, वेणी विशेष्यम्। विशालं क्रीडाङ्गणं। विशालं विशेषणं, क्रीडाङ्गणं विशेष्यम्। सुन्दरी बालिका। सुन्दरी विशेषणं, बालिका विशेष्यम्। श्वेतः चन्द्रः। श्वेतः विशेषणं, चन्द्रः विशेष्यम्। इदानीं भवत्यः एव शब्दद्वययुक्तं वाक्यं वदन्तु। तत्र किं विशेषणं, किं विशेष्यम् इत्यपि भवत्यः एव वदन्तु। वदन्ति वा? अस्तु, वदामः। भवती वदतु।
उत्तमा बालिका उत्तमा विशेषणं बालिका विशेष्यम् उत्तमम् धीरः बालकः धीरः विशेषणं बालकः विशेष्यम् नीलः मेघः नीलः विशेषणं मेघः विशेष्यम् उत्तमम् सुश्राव्यं सङ्गीतं सुश्राव्यं विशेषणं सङ्गीतं विशेष्यम् स्थूलः शिक्षकः स्थूलः विशेषणं शिक्षकः विशेष्यम् खल्वाटः पुरुषः खल्वाटः विशेषणं पुरुषः विशेष्यम् रमणीयं नाट्यं रमणीयं विशेषणं नाट्यं विशेष्यम् रुचिकरः पाकः रुचिकरः विशेषणं पाकः विशेष्यम् जो विशेष गुण कहता है वह विशेषण कहलाता है और जिसकी विशेषता बतलाता है वह विशेष्य कहलाता है। जैसे उत्तमः बालकः, यहाँ उत्तमः विशेषण है और बालकः विशेष्य है। इदानीं भवत्यः विशेषण विशेष्य युक्तं वाक्यं वक्तुं समर्थाः जाताः। तर्हि द्वयोः शब्दयोः मध्ये कः सम्बन्धः अस्ति इति इदानीं पश्यामः। उत्तमः बालकः, बालकः इति किं लिङ्गः शब्दः? पुल्लिङ्गः शब्दः। उत्तमः इति किं लिङ्गः शब्दः? पुल्लिङ्गः शब्दः। इत्युक्ते शब्दद्वयमपि पुल्लिङ्गे अस्ति। एतस्यैव किञ्चिदिव विश्लेषणं कुर्मः। उत्तमः बालकः, बालकः इति विशेष्यम्, उत्तमः इति विशेषणं। बालकः इति पुल्लिङ्गे अस्ति, उत्तमः इति अपि पुल्लिङ्गे अस्ति। इत्युक्ते विशेष्यं यस्मिन् लिङ्गे भवति तस्मिन्नेव लिङ्गे विशेषणमपि भवति। यतः विशेष्यस्य विशेषम् अंशं विशेषणं बोधयति। अतः विशेष्यम् अनुसृत्य विशेषणं भवति। यदि पुल्लिङ्गे विशेष्यमस्ति तर्हि विशेषणमपि पुल्लिङ्गे भवति। अन्यदेकं वाक्यं पश्यामः। उत्तमं वस्त्रं, वस्त्रम् इति किं लिङ्गः शब्दः? नपुंसकलिङ्गः शब्दः। उत्तमम् इत्युक्ते वस्त्रम् इति विशेष्यं नपुंसकलिङ्गं, तदर्थमेव उत्तमम् इति पदमपि नपुंसकलिङ्गे। बहु सम्यक् ज्ञातवत्यः। एतादृशानि उदाहरणानि भवत्यः एव इदानीं वदन्तु। वदन्ति वा? अस्तु, वदामः। भवती वदतु। सुन्दरं गृहं। समीचीनं। गृहमिति किं लिङ्गं? नपुंसकलिङ्गं। सुन्दरमिति किं लिङ्गं? नपुंसकलिङ्गम्। इत्युक्ते द्वयमपि पदं नपुंसकलिङ्गे अस्ति। भवत्याः वाक्यं सम्यक् अस्ति। भवती वदतु। प्रसिद्धं मन्दिरम्। उत्तमं। मन्दिरमिति पदं कस्मिन् लिङ्गे अस्ति? नपुंसकलिङ्गम्। प्रसिद्धमिति कस्मिन् लिङ्गे? नपुंसकलिङ्गम्। इत्युक्ते द्वयमपि समानलिङ्गे अस्ति। अतः भवत्याः वाक्यं सम्यक् अस्ति। उत्तमः शिक्षकः। शिक्षकः इति किं लिङ्गं? पुल्लिङ्गम्। उत्तमः इति किं लिङ्गं? पुल्लिङ्गम्। इत्युक्ते द्वयमपि पुल्लिङ्गे अस्ति। उत्तमः शिक्षकः, शिक्षकः इति विशेष्यं, तस्य विशेषं बोधयति उत्तममिति पदं। शिक्षकः पुल्लिङ्गे अस्ति, विशेष्यं पुल्लिङ्गे अस्ति, अतः विशेषणमपि पुल्लिङ्गे अस्ति। उत्तमः शिक्षकः। भवत्याः वाक्यं सम्यक् अस्ति। श्वेतः सुधाखण्डः। समीचीनं। सुधाखण्डः किं लिङ्गं? पुल्लिङ्गम्। श्वेतः किं लिङ्गं? पुल्लिङ्गम्। इत्युक्ते द्वयमपि पुल्लिङ्गे अस्ति। विशेष्यमपि पुल्लिङ्गे, विशेषणमपि पुल्लिङ्गे। अतः भवत्याः वाक्यमपि सम्यक् अस्ति। चतस्रः अपि बहु सम्यक् उक्तवत्यः। एतावत्पर्यन्तं पुल्लिङ्गस्य उदाहरणं वीक्षितवन्तः।
नपुंसकलिङ्गस्य उदाहरणमपि वीक्षितवन्तः। इदानीं स्त्रीलिङ्गस्य एकम् उदाहरणं पश्यामः। भवती एकं वाक्यं वदतु। दीर्घावेणी। उत्तमम्। दीर्घावेणी। वेणी इति पदं किं लिङ्गं? स्त्रीलिङ्गम्। दीर्घा इति पदं किं लिङ्गं? स्त्रीलिङ्गम्। इत्युक्ते शब्दद्वयमपि स्त्रीलिङ्गे अस्ति। अतः एतत् वाक्यं समीचीनम्। एतदपि समीचीनम्। एतदपि समीचीनम् इत्युक्ते विशेष्यपदानां यानि लिङ्गानि भवन्ति तानि एव लिङ्गानि विशेषणपदानामपि भवन्ति। उदाहरणार्थं किं लिङ्गं? किं लिङ्गं? किं लिङ्गं? किं लिङ्गं? तृतीयवाक्यस्य एतस्य किं लिङ्गं? एतस्य किं लिङ्गं? बहु समीचीनं। सम्यक् ज्ञातवत्यः खलु? विशेषण विशेष्ययोः समानं लिङ्गं भवति इति भवत्यः ज्ञातवत्यः। विशेषण विशेष्य के प्रयोग में हमें कई नियमों का पालन करना पड़ता है। जैसे विशेष्य जिस लिंग में होता है विशेषण भी उसी लिंग में रहना चाहिए। जैसे श्रेष्ठः ग्रंथः। इस वाक्य में ग्रंथ शब्द विशेष्य है, यह पुल्लिंग है, इसलिए विशेषण श्रेष्ठ शब्द भी पुल्लिंग ही होना चाहिए। इदानीं कांश्चन शब्दान् अहं वदामि। तत्र भवत्यः उत्तम इति शब्दं योजयन्तु, परन्तु चिन्तयित्वा वदन्तु। विशेष्यस्य यत् लिङ्गं भवति तद् विचिन्त्य वदन्तु। दण्डः, शिक्षकः, युतकं, पत्रिका, क्रीडाङ्गणं, वस्त्रं, कार्यक्रमः, मित्रं, गवाक्षः, मार्गः, लेखनी, वृक्षः, दन्तः, हारः, शाटिका, वस्त्रं, मुखं, कार्यं, दृश्यं। विशेषण विशेष्ययोः लिङ्गसम्बन्धः अस्ति इति भवत्यः ज्ञातवत्यः। इदानीं भवत्यः तादृशानि वाक्यानि वदन्तु। अत्र विभिन्नलिङ्गयुक्तानि पदानि सन्ति, वाक्यानि सन्ति। भवत्यः अपि विभिन्नलिङ्गयुक्तानि वाक्यानि वदन्तु। वदन्ति वा? अस्तु, वदामः। भवती वदतु। मधुरः कण्ठः। ज्येष्ठा बालिका। नूतनं नूपुरम्। स्थूलः दण्डः। सुन्दरी शाटिका। हरितं सस्यम्। उच्चैः वदतु। हरितं सस्यम्। वामनः बालकः। उत्तमम्। उत्तमः विनयः। शीतं जलम्। उन्नता महिला। क्रीडालुः बालकः। चपला जिह्वा। मनोहरं काव्यम्। उत्तमम्। उत्तमः विषयः। उत्तमा सखी। विशेषण विशेष्ययोः लिङ्गसम्बन्धः अस्ति इति ज्ञातवत्यः। एवमेव वचनसम्बन्धः अपि अस्ति। एतस्य सम्यक् अभ्यासं कुर्मः।
ग्रन्थः श्रेष्ठः अस्ति। ग्रन्थः श्रेष्ठः। ग्रन्थाः श्रेष्ठाः। ग्रन्थाः श्रेष्ठाः। ग्रन्थः श्रेष्ठः इत्युक्ते एकवचनं। ग्रन्थः श्रेष्ठः। ग्रन्थाः श्रेष्ठाः। ग्रन्थाः इति बहुवचनम्। अतः श्रेष्ठाः इति विशेषणमपि बहुवचने। उत्तमा पत्रिका। पत्रिका इति एकवचने अस्ति। पत्रिकाः दर्शयामि तदा उत्तमाः पत्रिकाः। पत्रिका उत्तमा। पत्रिकाः उत्तमाः। हरितं पर्णं। हरितानि पर्णानि। हरितं पर्णं। पर्णम् एकवचनं। हरितं पर्णं। पर्णानि बहुवचने। हरितानि पर्णानि। पुष्पं सुन्दरं। पुष्पम् एकवचनं। पुष्पं सुन्दरम्। पुष्पाणि सुन्दराणि। पुष्पाणि बहुवचने। अतः पुष्पाणि सुन्दराणि। इदानीम् अहम् एकैकं दर्शयामि। भवत्यः वदन्तु। विशेषणं योजयित्वा वदन्तु। ग्रन्थः श्रेष्ठः ग्रन्थः। ग्रन्थाः श्रेष्ठाः ग्रन्थाः। पत्रिकाः उत्तमाः पत्रिकाः। हरितं हरितं पर्णं। पर्णानि हरितानि पर्णानि। सुन्दरं सुन्दरं पुष्पं। पुष्पाणि सुन्दराणि पुष्पाणि। उत्तमम्। एवं विशेषणविशेष्ययोः मध्ये लिङ्गसम्बन्धः यथा अस्ति तथैव वचनसम्बन्धः अपि अस्ति इति भवत्यः ज्ञातवत्यः। दूसरा नियम यह है कि विशेष्य का जो वचन होता है विशेषण भी उसी वचन में होता है। जैसे उन्नताः वृक्षाः। इस वाक्य में विशेष्य वृक्ष शब्द बहुवचन में है, इसलिए विशेषण उन्नत शब्द का भी प्रयोग बहुवचन में किया गया है। एक वचन और द्विवचन में भी इसी प्रकार प्रयोग होता है। आ आ सद्विद्या यदि का चिंता। सद्विद्या यदि का चिंता। सद्विद्या यदि का चिंता। वराकोदर पूरणे। वराकोदर पूरणे। शुकोऽप्यशनमाप्नोति। शुकोऽप्यशनमाप्नोति। आ आ आ शुकोऽप्यशनमाप्नोति। राम रामेति च ब्रुवन्। राम रामेति च ब्रुवन्। राम रामेति च ब्रुवन्। राम रामेति च ब्रुवन्। सद्विद्या यदि का चिंता। वराकोदर पूरणे। शुकोऽप्यशनमाप्नोति। राम रामेति च ब्रुवन्। राम रामेति च ब्रुवन्।
श्रुतस्य सुभाषितस्य अर्थः एवमस्ति, यदि सद्विद्या अस्ति वराकस्य उदरस्य पूरणे का चिंता इत्युक्ते यदि विद्या अस्ति उदरपूरणं कष्टमेव न। यथा शुकः भवति, सः शुकः राम राम इति वक्तुं कथञ्चित् जानाति, परन्तु जनाः तत् श्रुत्वा एव फलादिकं यच्छन्ति। शुकस्य उदरस्य पूरणं सहजतया भवति। एवं शब्दद्वयस्य ज्ञानेन एव शुकस्य उदरपूरणं भवति। इत्युक्ते सद्विद्या अस्ति चेत् उदरपूरणं चिन्तनार्थं विषय एव न। एतादृश विद्यायाः महत्वम् अत्र ध्वन्यते। सुभाषित का अर्थ, यदि हमारे पास सद्विद्या है तो हमें जीविकोपार्जन में किसी प्रकार की कठिनाई नहीं होती है। जैसे तोता भी राम राम बोलकर अपना भोजन आसानी से प्राप्त कर लेता है। अहमिदानीम् एकां कथां वदामि, सावधानेन शृण्वन्तु। कस्मिंश्चित् राज्ये देवमित्रः नाम महाराजः आसीत्। तस्य त्रयः पुत्राः। ज्येष्ठस्य नाम सुकेशः, द्वितीयस्य नाम विरथः, तृतीयस्य नाम प्रतापः। गच्छता कालेन महाराजः वृद्धः जातः। तस्य मनसि एकः प्रश्नः उत्पन्नः, युवराजपदे त्रिषु पुत्रेषु कः प्रतिष्ठापनीयः इति। सः त्रयाणामपि पुत्राणां परीक्षां कर्तुम् इष्टवान्। मन्त्रिभिः सह समालोचनं कृतवान्। प्रथमतः ज्येष्ठं पुत्रं सुकेशं युवराजपदे प्रतिष्ठापितवान् तात्कालिकतया। कदाचित् कश्चन जनः युवराजस्य समीपे आगतवान्। रोदनं कुर्वन्नेव सः युवराजम् उक्तवान्, अद्य राजमाता अस्मादृशानां दरिद्राणां कुटीराणि अग्निना दग्धवती इति। तदा कुपितः युवराजः, भोः भवान् मम मातुः उपरि आक्षिपन् अस्ति। रे दुष्टा, राजमातुः विषये अपभाषणं कुर्वतः भवतः कियत् धैर्यम्? इतः परम् एकं वचनमपि भवान् वदति चेत् भवतः जिह्वां कर्तयिष्यामि, गच्छतु इतः। एवं युवराजः तर्जयित्वा तं प्रेषितवान्। एतस्याः घटनायाः अनन्तरं महाराजः तात्कालिकतया द्वितीयं पुत्रं विरथं युवराजस्थाने प्रतिष्ठापितवान्। कदाचित् कश्चन शिल्पकारः युवराजस्य समीपम् आगत्य, भोः युवराज, मम एकां सुन्दरीं मूर्तिं भवताम् अमात्यः कश्चन नाशितवान्। सः उक्तवान्, अस्माकं राज्ये महाराजस्य मूर्तिं विना अन्या कापि मूर्तिः न भवतु इति। एवं मम षण्मासानां प्रयत्नः नष्टः जातः इति सः रोदनं कृतवान्। तदा युवराजः स्वसचिवस्य विषये आक्षेपम् अकुर्वन् स्ववित्तकोशतः एव शिल्पकाराय धनं दापितवान्। सन्तुष्टः शिल्पकारः धनं नीतवान्। ततः केषाञ्चित् दिनानाम् अनन्तरं महाराजः तृतीयं पुत्रं प्रतापं युवराजपदे प्रतिष्ठापितवान्। कदाचित् कश्चन जनः रुदन् महाराजस्य आस्थानम् आगतवान्। युवराजस्य समीपे उक्तवान्, भोः युवराज, राज्ये महत् अन्यायं प्रचलति। यद्यपि अहं करं दत्तवान्, तथापि महाराजः देवमित्रः करं ददातु इति मां पीडितवान्। एवं करं दत्तवतः अपि मम महाराजः दण्डनं कृतवान्। एतेन मम बहु दुःखं जातम् इति। एतस्य वादं सावधानं पुत्रः श्रुतवान्। युवराजः
सावधानेन सर्वमपि अवलोकितवान्। सः चिन्तितवान् अत्र महाराजस्य दोषः अस्ति, दोषं कृतवतः महाराजस्य अपि दण्डनं भवेदेव, ताडनेन महाराजः दण्डनीयः इति निर्णयमपि युवराजः उक्तवान्। युवराजस्य निर्णयं श्रुत्वा महाराजस्य आनन्दः जातः। निश्चयेन भवान् युवराजपदे स्थातुं योग्यः अस्ति, अपराधिनम् अवश्यं दण्डयाम एव, तेनैव राज्ये सुस्थितिः भवति, भवानेव अग्रिमः महाराजः भविष्यति, भवानेव युवराजस्थाने विराजताम् इति तृतीयं पुत्रं प्रतापं युवराजस्थाने प्रतिष्ठापितवान्। अग्रे सः एव महाराजः उत्तमः इति ख्यातिं प्राप्तवान्। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक धन्यवाद।